अपुस्तकम् पुस्तकानि मह्यम् अतीव रोचते। मम समीपे बहूनि पुस्तकानि सन्ति। पुस्तकानि अतीव मनोहराणि सन्ति। मम समीपे चित्रपुस्तकम् अपि अस्ति। रमणीयचित्रचित्रम् आनन्दयति। पुस्तकानि ज्ञानस्य भण्डारः भवन्ति। पुस्तकानि अस्माकं मित्राणि सन्ति। पुस्तकाना संगति लाभप्रदा भवति। अस्माभिः पुस्तकानि रक्षणीयानि। स्वगृहे लघुः पुस्तकालयो निर्मातव्यः। पुस्तकेषु यत्र कुत्रचित् न लेखनीयम्। महापुरुष आजाद चंद्रशेखर महाशयपुरुष इति महापुरुष पुरुष महत् कार्य कृत्वा महापुरुष भवति। समाजहितार्थ राष्ट्रहितार्थ च यानि कार्याणि भवन्ति तानि एवं महत् कार्याणि भवन्ति। चंद्रशेखर आजाद एकमेव राष्ट्रसेवी महापुरुष अस्ति। 1906 ख्रिस्ताब्दे आजाद चंद्रशेखरस्य जन्म अभवत। अस्य जन्मभूमि भाभरा नामके ग्रामे जाबुआखे मंडले अस्ति। तस्य पिता सीताराम तिवारी माता च जगरानी देवी आसीत। चंद्रशेखरस्य अध्ययन वाराणस्या संस्कृत विद्यालय अभवत। स हिंदुस्तान सोशलिस्ट रिपब्लिकन आर्मी नामन संगठन कृतवान। आजाद चंद्रशेखर 1931 ख्रिस्ताब्दे इलाहाबाद नगरे प्रयाग नगरे वीरगतिम प्राप्नोत्। विद्यालय मम विद्यालय गुराडिया माता ग्रामे स्थित अस्ति। विद्यालयस्य भवनम् अतीव सुन्दरम् अस्ति। अहं प्रतिदिनं विद्यालय गच्छामि। अहं विद्यालय गत्वा गुरुन प्रणमामि। गुरव स्नेहेन पाठं पाठयन्ति। विद्यालये एकम् उद्यानम् अपि अस्ति। विद्यालय एका पुस्तकालय अस्ति। विद्यालय एक विशाल क्रीडाक्षेत्रम् अस्ति। तत्र छात्रा क्रीडन्ति। विद्यालय मह्यम् अतीव रोचते।